अग्निश्च म इन्द्रश्च मे अग्निश्च म इन्द्रश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे धाता च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्रृणौ च म इन्द्रश्च मे श्रृणौ च म इन्द्रश्च मे श्रृणौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे